तस्याः कदापि वसनाञ्चलखिलनोत्थ धन्यातिधन्यपवनेकृतार्थमानि योगीन्द्रदुर्गमगतिर्मधुसूदनोऽपि तस्या नमोऽस्तु वृषभानुः दिशेऽपि। ब्रह्मेश्वरादिसुदुरूहपदारविन्द श्रीमत्परात्परमाद्भुतवैभवायाः सर्वार्थसारसवर्षिकृपार्द्रदृष्टे तस्या नमोऽस्तु वृषभानुः महिम्ने। यो ब्रह्मरुद्रशुकनारदभीष्ममुख्यै रालक्षितो न सहसा पुरुषस्य तस्य सद्यो वशीकरणचूर्णमनन्तशक्तिं तं राधिकाचरणरेणुमनुस्मरामि। आद्यायमूर्धनि यदा पुरुदारगोप्यः काम्यं पदं प्रियगुणैरपि पेच्छमौलेः भावोत्सवेन भजतां रसकामधेनुं तं राधिकाचरणरेणुमहं स्मरामि। दिव्यप्रेमोदरससार्निजाङ्गसङ्ग पीयूषवीचिनीचयैर्भिषेचयन्ति कन्दर्पकोटीशरमूर्च्छितानन्दसूनु सञ्जीवनी जयति कापि निकुञ्जदेवी। तन्नः प्रतीक्षणचमत्कृतचारुलीला लावण्यमोहनमहामधुराङ्गभङ्गी राधाननं हि मधुरां कलानिधान भाविर्भविष्यति कदा रससिन्धुसारम्। यत्किङ्करीषु बहुशः खलु काकुवाणी नित्यं परस्य पुरुषस्य शिखण्डमौलेः तस्याः कदा रसनिधिर्वृषभानुजाया सत्केलिकुञ्जभवनाङ्गणमार्जनी स्याम्। वृन्दानि सर्वमहतामपहाय दूराद् वृन्दाटवीमनुसरप्रणयेन चेतः सत्तारिणीकृतसौभाग्यसुधारसौघं राधाभिधान्महि दिव्यनिधानमस्ति। केनापि नागरवरेण पदे निपत्य सम्प्रार्थितैकपरिरम्भरसोत्सवायाः सम्भ्रूविभङ्गमतिरङ्गनिधेः कदा ते श्रीराधिके नहि नहिति गिरः शृणोमि। यत्पादपद्मनखचन्द्रमणिछटाया
विस्फुजितं किमपि गोपवधूष्वदर्शी पूर्णानुरागरससागरसारमूर्तिः साराधिका मयि कदापि कृपां करोतु। उज्जृम्भमाणरसवार्निधेस्तरङ्गे रङ्गेरिव प्रणयलोलविलोचनायाः तस्याः कदानुभविता मयि पुण्यदृष्टिर्वृन्दाटवी नवनीकुञ्जगृहादिदेव्याः वृन्दावनेश्वरी तवैव पदारविन्दं प्रेमामृतैकमकरन्दरसौघपूर्णं हृद्यर्पितं मधुपतेः स्मरतापमुग्रं निर्वापय परमशीतलमाश्रयामि। राधाकरावचितपल्लवल्लरीके राधापदाङ्क्विलसन्मधुरस्थलीके राधा यशोमुखरमतखगाल्बलीके राधा विहारविपिने रमतां मनो मे। कृष्णामृतं चल विगाढुमितिरिताहं तावत् सहस्रजनि सखिया वदेति। इत्थं विहस्य वृषभानुसुते हलप्स्ये मानं कदा रसद केलिकदम्बजातम्। पादाङ्गुलीनिहितदृष्टिं पत्रपिष्णुं दूरादुदीक्षरसकेन्द्रमुखिन्दुबिम्बं वीक्षे चलत् पदगतिं चरिताभिरामां झङ्कारनूपुरवतीं बत कर्हि राधाम्। उज्जागरं रसिकनागरसङ्गरङ्गेः कुञ्जोदरी कृतवती नूमुदारजन्यां सुस्नापिता हि मधुनैव सुभोजिता त्वं राधे कदा स्वपिषि मत्करलालिताङ्घ्रिः। वैदग्ध्यसिन्धूर्नुराग्रसैकसिन्धूर्वात्सल्यसिन्धुरतिसान्द्रकृपैकसिन्धुः लावण्यसिन्धुरमृतछविरूपसिन्धुः श्रीराधिका स्फुरतु मे हृदि केलिसिन्धुः। दृष्ट्वैव चम्पकलतीव चमत्कृताङ्गी वेणुध्वनिं त्वचनिशम्य च विवलाङ्गी सा श्यामसुन्दरगुणैर्गीयमानेः प्रीता परिष्वजतु मां वृषभानुपुत्री। श्रीराधिके सुरतरङ्गिनितम्बभागे काञ्चीकलापकलहंसकलानुलापेः मञ्जीरमण्डलमण्डितकर्णकुण्डलैः
क्षीरसिञ्जित मधुव्रतगुञ्जताङ्घ्रि कङ्केरुहै शिशिरयस्वरश्चटाभिः श्रीराधिके सुरतरङ्गिणि दिव्यकेळि कल्लोलमालिनीलसत्वदनारविन्दे श्यामामृताम्बोनिधि संमतीव्रवेगी न्यावर्तनाभिरुचिरे